नमः सिद्धेभ्यः। जय आदि ब्रह्मा ऋषभ देव भगवान की जय। अयोध्या शाश्वत तीर्थ क्षेत्र की जय। शाश्वत जन्मभूमि अयोध्या तीर्थ क्षेत्र की जय। भव्यात्माओं, भगवान ऋषभ देव के जन्म जयंती महोत्सव की आज पूर्व बेला है। आज है चैत्र कृष्णा अष्टमी का पवित्र दिवस। भगवान शीतलनाथ के गर्भ कल्याणक से आज का दिवस प्रारंभ हुआ। प्रातःकाल रत्नवृष्टि हुई और भद्दिलपुर तीर्थ का स्मरण किया गया। अब भगवान ऋषभ देव की जन्म जयंती महोत्सव मनाने के लिए पूरे अवध प्रांत के लोग प्रतिवर्ष की तरह से अयोध्या में आकर और रथ यात्रा आदि कार्यक्रम करने वाले हैं। अयोध्या दिगंबर जैन तीर्थ क्षेत्र कमेटी की ओर से पूरी तैयारियां चल रही हैं और आज भगवान के जन्म जयंती महोत्सव को मनाने के लिए जहां पूज्य गणिनी प्रमुख श्री ज्ञानमती माता जी जैन समाज की सर्वोच्च साध्वी अपने पूरे संघ के साथ अयोध्या में विराजमान हैं, वहीं आचार्य श्री शांति सागर महाराज की परंपरा के षष्ठम पट्टाचार्य श्री अभिनंदन सागर महाराज की संघस्थ शिष्या मुनि श्री दया सागर महाराज से दीक्षित गणिनी आरिका श्री प्रज्ञामती माता जी, गणिनी आरिका श्री सुप्रकाशमती माता जी आदि 9 आरिका माताओं का संघ अभी आज 5 बजे सायंकाल में अब से ठीक 1.5 घंटे के बाद अयोध्या पावन तीर्थ पहुंच रहा है। उसकी मंगल अगवानी करने के लिए भक्तगण पूज्य माता के संग के साथ में अभी अगवानी करने के लिए जाएंगे हम सब। और कल 18 साधु पिच्छीधारी साधुओं के पावन सानिध्य में भगवान की जन्म जयंती का कार्यक्रम होने जा रहा है। आज जन्म जयंती की पूर्व बेला में भक्तामर स्तोत्र के माध्यम से 48 दीपों के द्वारा दीप आराधना प्रारंभ हो रही है। जय ऋषभदेव भगवान की जय। पूज्य गणिनी प्रमुख श्री ज्ञानमती माता जी की जय। भगवान ऋषभदेव के जन्म जयंती महोत्सव की जय। भक्तामर प्रणत मौलिमणि प्रभाणा मुद्योतकं दलित पाप तमो वितानम। सम्यक् प्रणम्य जिन पादयुगं युगादा बालम्बनं भवजले पततां जनानाम्। ओम ह्रीं प्रणत देव समो मुकुटाग्र मणि द्योतकाय महापापांधकाय विनाशनाय श्री आदि परमेश्वराय दीपम निर्पामिति स्वाहा। कैमरे के आगे से कोई ना निकले, ध्यान दें। यह संस्तुता सकल वाङ्मय तत्त्वबोधां दुद्भूत बुद्धिपटुभिः सुरलोकनाथैः। स्तोत्रैर्जगत्त्रितचित्तहरैरुदारैः स्तोषै किलाहमपि तं प्रथमं जिनेन्द्रम्। ओम ह्रीं गणधर चारण समस्त ऋषीन्द्र चंद्रादित्य सुरेंद्र नागेंद्र चतुर्विध मुनीन्द्र स्तु चरणारविंदाय श्री आदि परमेश्वराय दीपम निर्पामीति स्वाहा। बुद्ध्या विनापि विबुधार्चित पादपीठ स्तोतुं समुद्यतमतिर्विगतत्रपोऽहम्। बालं विहाय जलसंस्थितमिन्दुबिम्ब मन्य कैच्छति जनः सहसा ग्रहीतुम्। ओम ह्रीं विगत बुद्धि गर्वा पार्श्वे श्रीमान तुंगा श्रीमन्मान तुंगाचार भक्ति सहिता श्री आदि परमेश्वराय दीपम निर्पामीति स्वाहा। वक्तुं गुणान् गुण समुद्र शशांक कांतान् कस्ते क्षमः सुरगुरु प्रतिमोऽपि बुद्ध्या। कल्पान्तकाल पवनोद्धतनक्रचक्रं को वा तरितुमलमम्बुनिधिम्बुजाभ्याम्। ओम ह्रीं त्रिभुवन गुण समुद्र चंद्रकांति मणि तेज शरीर समस्त सुरनाथ स्तुत श्री आदि परमेश्वराय दीपम निर्पामीति स्वाहा। सोऽहं तथापि तव भक्तिवशान् मुनीश कर्तुं स्तवं विगत शक्तिरपि प्रवृत्तः। प्रीत्यात्मवीर्यमविचार्य मृगी मृगेन्द्रं नाभ्येति किं निजशिशो परिपालनार्थम्। ओम रे समस्त गणधरादि मुनिवर प्रतिपालक मृग बालवत श्री आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। अल्पश्रुतं श्रुतवतां परिहास धाम तद्भक्तिरेव मुखरी कुरुते बलान्मा। यत्कोकिल किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानि करैकहेतु। ओम ह्रीं श्री जिनेन्द्र चंद्र भक्ति सर्व सौख्य तुच्छ भक्ति बहु सुखदायका जिनेन्द्र जिनादि परमेश्वरा दीपं निर्पामीति। स्वाहा। तत्संस्थमेन भव सन्तति सन्निबद्धं पापं क्षणाक्षयमुपैति शरीर भाजाम्। आक्रान्तलोकमलिनीलमशेषमाशु सूर्यांशुभिन्नमिव शार्वरमन्धकारम्। ओम रे अनंत भव पातक सर्वनाशकाय तव स्तुति सौख्यदायकाय श्री आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। मत्वीति नाथ तव संस्तवनं मयिद् मारभ्यते तनुधियापि तव प्रभावात्। चेतो हरिष्यति शतां नलिनीदलेषु मुक्ता फलद्युतिमुपैति ननोदवेन्दुः। ओम ह्रीं जिनेन्द्र स्तवन सत्पुरुष चमत्काराय श्री आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। आस्तां तव स्तवन मस्त समस्त दोषं तत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासवाञ्जी। ओम ह्रीं श्री जिन पूजन स्तवन कथा श्रवणेन जगत्रे भविजीव समस्त पाप गुणाशनाश आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। नात्यद्भुतं भुवन भूषण भूतनाथ भूतर्गुण भुवि भवन्तमभीष्टवन्तः। तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं यह्यनात्मसमं करोति। ओम ह्रीं त्रैलोक्य अनुपम गुणमंडित समस्त उपमा सहिताय श्री आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। दृष्ट्वा भवन्तमनिमेष विलोकनीयं नान्यत्र तोषमुपयाति जनस्य चक्षु। पीत्वा पय शशिकरद्युतिदुग्धसिन्धो क्षारं जलं जलनिधेरसितुं कैचेत्। ओम ह्रीं जिनेन्द्र दर्शन अनंत भव संचित अग समूह विनाशनाश आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। यही शांति राग रुचि भी परमाणुभिस्त्वं निर्मापितस्त्रिभुवनैकललाम भूत। तावन्त एव खलु तेऽप्यणवा पृथिव्यां यत्ते समानमपरं न हि रूपमस्ति। ओम ह्रीं त्रिभुवन शांति स्वरूप गुण त्रिभुवन तिलकाय आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। वक्त्रं क्वति सुर नरोरग नेत्रहारि निशेष निर्जित जगत्त्रितयोपमानम्। बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। ओम ह्रीं त्रैलोक्य विजयी रूपातिशय अनंत चंद्र तेजो जित्री सदा तेज पुंजायमान शादि परमेश्वराय दीपं निर्पामीति। स्वाहा। संपूर्ण मंडल शशांक कला कलाप शुभ्रा गुणास्त्रिभुवनं तव लंघयन्ति। ये संश्रितास्त्रिजगदीश्वरनाथमेकं कस्तान्निवारयति संचरतो यथेष्टम्। ओम ह्रीं शुभ्र गुणातिशय रूप त्रिभुवन जिनेन्द्र गुण विराजमान आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। चित्रं किमत्र यदि ते त्रिदशाङ्गिनाभिर्नीतं मनागपि मनो न विकार मार्गम्। कल्पान्तकालमरुता चलिताचलेन किमन्दराद्रिशिखरं चलितं कदाचित्। ओम ह्रीं मेरुवत अचल शील शिरोमणीय चतुर्वेद वनिता विकारे शील समुद्राश आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। निर्धूमवर्तिरपवर्जित तैलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि। गम्यो न जातु मरुतां चलिताचलानां दीपोपरत्स्वमसि नाथ जगत्प्रकाशः। ओम ह्रीं धूम स्नेह वर्त्यादि विघ्न रहित त्रैलोक्य परम केवल दीपकाशी आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। नास्तं कदाचिदुपयासि न राहुगम्यः स्पष्टीकरोषि सहसा युगपज्जगन्ति। नाम्बोदरोदर निरुद्ध महाप्रभाव सूर्यातिशायि महिमासि मुनीन्द्रलोके। ओम ह्रीं राहु चंद्र पूजित निरावरण ज्योति रूप लोकालोकित सदोदयाशि आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। नित्योदयं दलित मोहे महान्धिकारं गम्यं न राहुवदनस्य न वारिदानां। विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतय जगदपूर्वशशाङ्कबिम्बम्। ओम ह्रीं नित्योदय रूप अगम्य राहु त्रिभुवन सर्वकला सहित विराजमानाश आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। किं सर्वरीषु शशिनानि विवस्वता वा युष्मन्मुखेन्दुदलितेषु तमस्सु नाथ। निष्पन्नशालि वनशालिनि जीवलोके कार्यं कियज्जलधरैर्जलभारनम्रैः। ओम ह्रीं चंद्र सूर्योदयास्त रजनी दिवारहित परम केवलोदय सदा दीप्ति विराजमानाय श्री आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशं नैवं तथा हरिहरादिषु नायकेषु। तेजस्फुरन्मणिषु याति यथा महत्त्वं नैवं तु काच शकले किरणाकुलेऽपि। ओम ह्रीं हरिहरादि ज्ञान रहित परम ज्योति केवल ज्ञान सहिता श्री आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। मन्ये वरं हरिहरादयैव दृष्टा दृष्टिषु येषु हृदयं त्वयि तोषमेति। किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनोहरति नाथ भवान्तरेऽपि। ओम ह्रीं अधोलोक त्रिभुवन। ओम ह्रीं त्रिभुवन मनोमोहन जिनेन्द्र रूपान्य दृष्टांत रहित परम मंडिता से आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासुतं तदुपमं जननी प्रसूता। सर्वादिशो ददति वाणि सहस्ररश्मिं प्राच्येव दिग्जनयति स्फुरदंशुजालम्। ओम ह्रीं श्री जिनवर माता जनित जिनेन्द्र पूर्व दिग्भास्कर केवल ज्ञान भास्कराय श्री आदि ब्रह्म जिनाय दीपं निर्पामीति। स्वाहा। त्वामामनन्ति मुनियः परमं पुमांस मादित्यवर्णममलं तमसः पुरस्तात्। त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्या शिवा शिवपदस्य मुनीन्द्रपन्थः। ओम ह्रीं त्रैलोक्य पावन आदित्यवर्ण परमष्टोत्तर शतलक्षण नव सद्व्यंजनाय समुदाय श्री 1008 मंडिताय श्री आदि जिनेन्द्राय दीपं निर्पामीति। स्वाहा। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यं ब्रह्माणमीश्वरमनन्तमनङ्गकेतुं। योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ओम ह्रीं ब्रह्मा विष्णु श्रीकंठ गणपति त्रिभुवन देवत्व सहिताय श्री आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। बुद्धस्त्वमेव विबुधार्चित बुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रय शङ्करत्वात्। दातासि धीर शिवमार्गविधेर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि। ओम ह्रीं बुद्ध शंकर शेषधर ब्रह्मा नाम सहिताय श्री आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। तुभ्यं नमस्त्रिभुवनार्तिहराय नाथ तुभ्यं नमः क्षितितलामलभूषणाय। तुभ्यं नमस्त्रिजगता परमेश्वराय तुभ्यं नमो जिन भवोदधिशोषणाय। ओम ह्रीं अधोलोक मध्यलोक ऊर्ध्वलोक त्रय कृता हो रात्रि। नमस्कार समस्त आर्त रौद्र विनाशक त्रिभुवनेश्वर बहुदैतरण तारण समर्थाश आदि परमेश्वराय दीपं निर्पामीति। को विस्मयोऽत्र यदीनां गुणैरशेषैस्त्वं संश्रितो निरवकाशतया मुनीश। दोषैरुपात विविधाश्रयजात गर्वै स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि। ओम ह्रीं श्री परम गुणाश्रित अवगुण अनाश्रित श्री आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। उच्चैरशोक तरु संश्रित मुन्मयूख मा भाति रूपममलं भवतो नितान्तम्। स्पष्टो किरणमस्तमो वितानं बिम्बं रवेरिव पयोधर पार्श्ववर्ती। ओम ह्रीं अशोक वृक्ष प्रात्याश्रित श्री आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। सिंहासने मणिमयूख शिखा विचित्रे विभ्राजते तव वपुः कनिकावदातम्। बिम्बं वियद्विलसदंशुलतावितानं तुङ्गोदयादृशिरसीव सहस्ररश्मिः। ओम ह्रीं सिंहासन प्रात्याश्रित श्री आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। कुन्दावदात चल चामर चारु शोभं विभ्राजते तव वपुः कलदौतकान्तम्। उद्यच्छशाङ्कशुचिनिर्झरवारिधार मुच्चैस्तटं सुरगिरेरिव शातकौम्भम्। ओम ह्रीं चतुष्षष्टि चामर प्रात्याश्रित श्री आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। छत्रत्रयं तव विभाति शशाङ्क कान्त मुच्चैस्थितं स्थगित भानुकर प्रतापम्। मुक्ताफलप्रकरजालविवृद्धशोभं प्रख्यापय त्रिजगतः परमेश्वरत्वम्। ओम ह्रीं श्री छत्रत्र प्रात्याश्रित श्री आदि परमेश्वराय दीपं निर्पामीति। स्वाहा। गंभीर रवपूरित दिग्विभाग त्रैलोक्य लोक शुभ संगम भूति दक्षः। सद्धर्मराज जय घोषण घोषकः सन् खेदुन्दुभिर्ध्वनति ते यशसः प्रवादी। ओम ह्रीं अष्टादश कोटि वादित्र प्रात्याश्रिता श्री परमादि परमेश्वराय दीपं निर्पामीति। स्वाहा। मंदार सुंदर नमेरु सुपारिजात संतान कादि कुसुमोत्कर वृष्टिरुद्धा। गन्धोदबिन्दु शुभमन्द मरुत्प्रपाता दिव्या दिवः पतति ते वचसां ततिर्वा। ओम ह्रीं समस्त पुष्प जाति वृष्टि प्रात्याश्रिता श्री परमादि परमेश्वराय दीपं निर्पामीति। स्वाहा। सुमत् प्रभावलय भूरि विभाविभोस्ते लोकत्रये द्युतिमतां द्युतिमाक्षिपन्ति। प्रोद्यद्दिवाकर निरन्तर भूरि संख्या दीप्त्या जयत्यपि निशामपि सोम सौम्या। ओम ह्रीं श्री कोटि भास्कर प्रभा मंडित भामंडल प्रात्याश्रिता श्री परमादि परमेश्वराय दीपं निर्पामीति। स्वाहा। स्वर्गापवर्गि गम मार्गे विमार्गणेष्टा सद्धर्म तत्त्व कथनैक पटुस्त्रिलोक्या। दिव्यध्वनिर्भवति ते विशदार्थ सर्व भाषा स्वभाव परिणाम गुणैः प्रयोज्यः। ओम ह्रीं जलधर पटल गर्जित ध्वनि योजन प्रमाण प्रात्याश्रिता श्री परमादि परमेश्वराय दीपं निर्पामीति। स्वाहा। मुनिद्रहीम नव पंकज पुंजिकांति पर्युल्लसन्नखमयूख शिखाभिरामो। पादौ पदानि तव यत्र जिनेन्द्र धत्तः पद्मानि तत्र विबुधा परिकल्पयन्ति। ओम ह्रीं हेम कमलोपरिकृत गमन देवकृतातिशय सीता श्री परमादि परमेश्वराय दीपं निर्पामीति। स्वाहा। इत्थं यथा तव विभूतिरभूज्जिनेन्द्र धर्मोपदेशन विधौ न तथा परस्य। यादृक् प्रभादिनक्रतः प्रहतान्धकारा तादृक् कृतो ग्रहगणस्य विकासिनोऽपि। ओम ह्रीं धर्मोपदेश समय समोसम विभूति मंडिता श्री परमादि परमेश्वराय दीपं निर्पामीति। स्वाहा। श्रुतन्मदाविल विलोल कपोल मूल मत भ्रमद भ्रमरनादि विवृद्ध कोपम। ऐरावतावमिभमुद्धतमापतन्तं दृष्ट्वा भयं भवति नो भवदाश्रितानाम्। ओम ह्रीं मस्तक गलित मद सुर गजेंद्र महादुद्धर भय विनाश का श्री परमादि परमेश्वर दीपम निर्पामिति। स्वाहा। नीब कुंभ गलदोज्ज्वल शोणिताक्त मुक्ता फल प्रकर भूषित भूमि भागः। क्रमाक्रमगतं हरिणाधिपोऽपि नाक्रामति क्रमयुगाचल संश्रितं ते। ओम ह्रीं श्री आदिदेव प्रसादान महासिंह भय विनाशकाय श्री युगादिदेव परमेश्वर दीपम निर्पामिति। स्वाहा। कल्पान्ति कालि पवनोदत वह्निकल्पं दावानलं ज्वलितमोज्ज्वलमोस्फुलिङ्गम्। विश्वं जिगत्सुमिव सम्मुखमापतन्तं त्वन्नाम कीर्तनजलं शमयत्यशेषम्। ओम ह्रीं श्री विश्व भक्षण समर्थ महावन्य विनाशकाय जिन नाम जलाशय आदि ब्रह्मणे दीपम निर्पामिति। स्वाहा। प्रत्यक्षणं शमद कोकिल कंठ नीलं क्रोधोद्धतं फणिनमोत्फणमापतन्तम्। आक्रामति क्रमयुगेण निरस्तशङ्कस्त्वन्नाम नागदमनि हृदयस्य पुंसः। ओम ह्रीं रक्तनयन सर्प जिन नाम नागदमनी औषधि समस्त भय विनाशकाय श्री आदि परमेश्वराय दीपम निर्पामिति। स्वाहा। बलगतुरंग गज गर्जित भीमनाद माजो बलम बलवतामपि भूपतीनाम्। उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात्तमैवाशुभिदामुपैति। ओम ह्रीं कहाँ गया? ओम ह्रीं महासंग्राम भय विनाश का सर्वांग रक्षण करा श्री प्रथम जिनेन्द्र दीपम निर्पामिति। स्वाहा। कुंताग्रे भिन्न गज शोणित वारिवाह विगावतार तरुणा तुर्योध भीमे। युद्धे जयं विजित दुर्जय जेय पक्षास्त्वत्पादपङ्कजवना श्रयिणो लभन्ते। ओम ह्रीं महारिपु युद्धे जय विजय प्राप्त का श्री आदि पर बृहस्पतीश्वराय दीपम निर्पामिति। स्वाहा। अम्बो निधोक्षुभित भीषण नक्र चक्र पाठीन पीठ भयदोल्वण वाडवाग्नौ। रङ्गतरङ्गशिखरस्थितयान पात्रास्त्रासं विहाय भवत स्मरणाद् व्रजन्ति। ओम ह्रीं महासमुद्र चलित वात महादुर्जय भय विनाश का श्री आदि परमेश्वराय दीपम निर्पामिति। स्वाहा। उद्भूत भीषण जलोदर भार भुग्ना शुचां दशामुपगताश्च्युत जीविताशा। तत्पादपङ्कजरजोऽमृतदिग्धदेहा मर्त्या भवन्ति मकरध्वजतुल्यरूपः। ओम ह्रीं दंशताप जलंधर ओम ह्रीं दस्ताप जलंधर अष्टादश कुष्ठ सन्निपात महारोग विनाश का परम कामदेव रूप लक्ष्मीदायक आदिजनेश्वराय दीपम निर्पामिति। स्वाहा। आपादि कंठ मुरु शंकल वेष्टितांगा गाढं ब्रहन निगड कोटि निगृष्टि जंघा। तन्नाम मन्त्रमनिशं मनुजा स्मरन्त सद्या स्वयं विगत बन्ध भया भवन्ति। ओम ह्रीं महाबंधन आपाद कंठ पर्यंत बैरी कृत उपद्रव भय विघाताय श्री आदि परमेश्वराय दीपम निर्पामिति। स्वाहा। मत्तद्वीपेन्द्र मृगराज दवानलाय संग्राम वारिधि महो दर्बन्धिनोत्थम्। तस्याशु नाशमुपयाति भयं भियेव यस्तावकं स्तवमिमं मतिमानधीते। ओम ह्रीं सिंह गजेंद्र राक्षस भूत पिशाच साकिनी रिपु परमोपद्रव विनाशकाय श्री आदि परमेश्वराय दीपम निर्पामिति। स्वाहा। अंतिम श्लोक के साथ सब लोग बहुत अच्छे भक्ति भाव समर्पण के साथ दीप समर्पित करेंगे। स्तोत्र स्रजं तव जिनेन्द्र गुण निबद्धां भक्त्या मया विविध वर्ण विचित्र पुष्पां। ते जनो यय्य कण्ठगतामजस्रं तम्मानतुङ्गमवशा समुपैति लक्ष्मीः। ॐ ह्रीं पठन पाठन श्रोतव्य श्रद्धावनत मानतुंगाचार्यादि समस्त जीव कल्याणदाय श्री आदि परमेश्वराय। दीपं निर्पामिति स्वाहा। एक अर्घ चढ़ाएंगे भगवान ऋषभदेव के लिए। भक्तामर के अधिपति जिनवर की पूजन से शिव द्वार मिले, गुरुदेव युगादि पुरुष के अर्चन से सुख का भंडार मिले। ओम ह्रीं भक्तामर स्वामिने श्री आदिनाथ जिनेन्द्राय जय माला महार्घ्यम पूर्णार्घ्यम निर्पामिति स्वाहा। आज हमारे बीच में अभिषेक पाटिल कोल्हापुर से पधारे हैं। इनका जन्म दिवस है, तो अयोध्या तीर्थ कमेटी की ओर से इनका बहुत बहुत स्वागत। अखिल भारतवर्षीय दिगंबर जैन युवा परिषद के सभी कार्यकर्ता हैं और उनमें साथ में हमारे सौरभ जी गाठ जो यहाँ के युवा परिषद के महामंत्री हैं, अभिषेक जी पाटिल जो कार्याध्यक्ष हैं और हमारे विपिन जी गाठ मंत्री भी पधारे हुए हैं। उनका सभी का यहाँ पे सम्मान हम यहाँ पर कर रहे हैं। पूज्य माता जी से भी वो छोटा आशीर्वाद प्राप्त करके आज जन्म दिवस के अवसर पर इनको शुभकामनाएं दे रहे हैं। तो ऐसे युवा परिषद कोल्हापुर के सभी पदाधिकारी कार्यकर्ता भी इस अवसर पर हम सबके साथ कार्य करते रहें और इनके जन्म दिवस पर कोल्हापुर के अभिषेक पाटिल जी के जन्म दिवस पर हम सब की ओर से बहुत बहुत हार्दिक शुभकामनाएं। माता जी से भी साहित्य लेकर आशीर्वाद प्राप्त करें। अभिषेक पाटिल आ जाए इधर। जन्म दिवस के अवसर पर अगला साल नया खूब मंगलमय हो, बहुत बहुत मंगल आशीर्वाद के साथ। आज आपका सबसे बड़ा सौभाग्य यही है कि शाश्वत तीर्थ अयोध्या में भगवान ऋषभदेव की छत्र छाया में विश्व की सर्वोच्च साध्वी गणिनी प्रमुख श्री ज्ञानमती माता के मंगल आशीर्वाद को आप जन्म दिवस के दिन प्राप्त कर रहे हैं। इसका अर्थ ही है आपका भविष्य उज्जवल है, नया साल खूब मंगलमय के साथ व्यतीत हो, यही सबके लिए मंगल आशीर्वाद है। हाँ, इन अभिषेक पाटिल जी ने अभी आचार्य शांति सागर महाराज का गुणानुवाद समारोह जो किया हमने 14 दिन तक, इन्होंने आचार्य श्री के चातुर्मास स्थलों के मंदिरों के दुर्लभ चित्रों को भेजने में हमारी बहुत अच्छी सहायता की है, पुण्य के भागी बने हैं। तो अब आपको जानना है, कल भगवान ऋषभदेव का जन्म कल्याणक महोत्सव है। आइए, लीजिए पूज्य गणनी ज्ञानमती माता के चित्र को आप अपने घरों में रखें। आइए, भगवान ऋषभदेव के जन्म कल्याणक के उपलक्ष्य में कल प्रातः से ही जो 6 बजे से 7 बजे तक अभिषेक का कार्यक्रम चलता है वो चलेगा। पुनः रथ यात्रा का कार्यक्रम रहेगा, जो विशाल रथ यात्रा अयोध्या के अनेक मार्गों से निकलकर भगवान ऋषभदेव के जन्म स्थल टोंक तक पहुंचती है, वहां जाएगी। पुनः दिन में 1 बजे से कार्यक्रम है, जिसके अंदर जो पुरस्कार वितरण का कार्यक्रम बताया गया है वो रहेगा। पुनः भगवान ऋषभदेव की 31 फुट उत्तुंग प्रतिमा का।